ॐ श्री सिद्धकुञ्जिकास्तोत्रं शिव उवाच शृणुदेवि प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमं येन मन्त्रप्रभावेण चण्डीजापशुभो भवेत् न कवचन्नार्गलास्तोत्रं कीलकन्नरहस्यकम् न सूक्तन्नापि ध्यानञ्च न्यासो न च वार्चनं कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत् अतिगुह्यतरं देवी देवानामपि दुर्लभम् गोपनीयं प्रयत्नेन स्वयोनिरिव पार्वती मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकं पाठमात्रेण संसिद्धेत् कुञ्जिकास्तोत्रमुत्तमम् अथ मन्त्रः ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे ॐ ग्लौं हूं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डायै विच्चे ज्वल हौं सौं लौं क्षं फट् स्वाहा नमस्ते रुद्ररूपिण्यै नमस्ते मधुमर्दिनि नमः कैटभहारिण्यै नमस्ते महिषार्दिनि नमस्ते शुंभंत्रे चशुंभासुरघाति ही महादेवी जपों सिद्धंकुष्वे अयारीसृष्टि ह्रींकारी प्रतिपालिका क्लींकारी कामण्यीजूपे नमोस्तु नमोस्तुते चण्डघाती च यैकारी वरदायिनी चाभयदा नित्यं नमस्ते मन्त्ररूपिणी धान् धीन्धून्धुर्जटेः पत्नी वां वीं वूं वागधीश्वरी क्रां क्रीं क्रूं देवी शां श्रीं शूं मे कुरु हूं हूं हूङ्काररूपिण्यै जं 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 जम्भनादिनी भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्यैते नमो नमः तं पं यं शं वीन्दू ऐं वीं हौं क्षं धिजाग्रं धिजाग्रं त्रोटय त्रोटय दीप्तं कुरु कुरु स्वाहा पां पीं पूं पार्वतीपूर्णाखां खीं खूं खेचरी तथा सां सीं सप्तशती देव्या मन्त्रसिद्धिं कुरुष्व मे इदं तु कुञ्जिकास्तोत्रं मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यं गोपितं पार्वती यस्तु कुञ्जिकया देवी हीनां सप्तशतीं पठेत् न तस्य जायते सिद्धि ररण्येरोदनै यथा श्रीरुद्रयामले गौरीतन्त्रे शिवपार्वतीसंवादे कुञ्जिकास्तोत्रं जगदम्बार्पणमस्तु